श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे अष्टमः सर्गः। ततो नीलाम्बुदनिभः प्रहस्तो नाम राक्षसः अब्रवीत् प्राञ्जलिर्वाक्यं शूरः सेनापतिस्तदा। देवदानवगन्धर्वाः पिशाचपतगोरगाः न त्वां धर्षयितुं शक्ताः किं पुनः वानरारणे। सर्वे प्रमत्ता विश्वस्ताः वञ्चिता स्म हनुमता न हि मे जीवतो गच्छेत् जीवन् सवनगोचरः। सर्वां सागरपर्यन्तां सशैलवनकाननां करोम्यवानरां भूमिम् आज्ञापयतु मां भवान्। रक्षां चैव विधास्यामि वानराद्रजनीचरा नागमिष्यति ते दुःखं किञ्चिदात्मापराधजम्। अब्रवीत्तु सुसंक्रुद्धः दुर्मुखो नाम राक्षसः इदं न क्षमणीयं हि सर्वेषां नः प्रदर्शनम्। अयं परिभवो भूयः पुरस्यान्तःपुरस्य च श्रीमतो राक्षसेन्द्रस्य वानरेण प्रदर्शनम्। अस्मिन् मुहूर्ते हत्वैकः निवर्तिष्यामि वानरान् प्रविष्टान् सागरं भीमम् अम्बरं वा रसातलम्। ततो ब्रवीत् सुसंक्रुद्धः वज्रदंष्ट्रो महाबलः प्रगृह्य परिघं घोरं मां शशोणितरूषितम्। किं वो हनुमता कार्यं कृपणेन तरस्विना रामे तिष्ठति दुर्धर्षे स सुग्रीवे स लक्ष्मणे। अद्य रामं स सुग्रीवं परिघेण स लक्ष्मणम् आगमिष्यामि हत्वैकः विक्षोभ्य हरिवाहिनीम्। इदं ममापरं वाक्यं शृणु राजन् यदीच्छसि उपायकुशलो ह्येव जयेत् शत्रून् अतन्द्रितः। कामरूपधराः शूराः सुभीमा भीमदर्शनाः राक्षसा वा सहस्राणि राक्षसाधिपनिश्चिताः। काकुत्स्थम् उपसंगम्य बिभ्रतो मानुषं वपुः सर्वे ह्यसम्भ्रमा भूत्वा ब्रुवन्तु रघुसत्तमम्। प्रेषिता भरतेन स्म भ्रात्रा तव यवीयसा स हि सेनां समुत्थाप्य क्षिप्रमेवोपयास्यति। ततो वयमितस्तूर्णं शूलशक्तिगदाधराः चापबाणासि हस्ताश्च त्वरितास्तत्र यामः। आकाशे गणशः स्थित्वा
हत्वा तां हरिवाहिनीम् अश्मशस्त्रमहावृष्ट्या प्रापयामयमक्षयम् एवं चेदुपसर्पेताम् अनयं रामलक्ष्मणौ अवश्यम् अपनीतेन जहतामेव जीवितम् कौम्भकर्णिः ततो वीरः निकुम्भो नाम वीर्यवान् अब्रवीत् परमक्रुद्धः रावणं लोकरावणम् सर्वे भवन्तः तिष्ठन्तु महाराजेन सङ्गताः अहमेको हनिष्यामि राघवं सह लक्ष्मणम् सुग्रीवं च हनूमन्तं सर्वानेव च वानरान् ततो वज्रहनुर्नाम राक्षसः पर्वतोपमः क्रुद्धः परिलिहन् वक्त्रं जिह्वया वाक्यमब्रवीत् स्वैरं कुर्वन्तु कार्याणि भवन्तो विगतज्वराः एकोऽहं भक्षयिष्यामि तान् सर्वान् हर्यूथपान् स्वस्थाः क्रीडन्तु निश्चिन्ताः पिबन्तो मधुवारुणीम् अहमेको वधिष्यामि सुग्रीवं सह लक्ष्मणम् अंगदं च हनूमन्तं रामं च रणकुञ्जरम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 8मः सर्गः।